जय शनिदेव दोस्तों आज शनिदेव का दिन है। भगवान शनिदेव को समर्पित होता है, यानी कि शनिवार का दिन भगवान शनिदेव को समर्पित होने के साथ साथ शनिदेव भगवान को भोलेनाथ का रुद्र अवतार भी माना जाता है। दोस्तों, भगवान शिव का एक जो रुद्र अवतार है वो शनिदेव ही है। यानी कि दोस्तों, आप देखेंगे कि अगर आपके जीवन में कोई भी कष्ट बाधा है तो उस कष्ट बाधा को दूर करने के लिए भगवान शनिदेव तैयार हैं। भगवान शनिदेव को प्रसन्न करते हैं तो अगर आप अपने जीवन में खुशियाँ पाना संभव होता है, यानी कि आप चाहते हैं खुशियाँ पाना, तो भगवान शनिदेव को प्रसन्न कीजिए दोस्तों। और भगवान शनिदेव को प्रसन्न करना बहुत ज़रूरी होता है। मंत्रों का जाप किया जाता है, यानी कि भगवान शनिदेव को मंत्र सबसे ज़्यादा प्रिय है। तो अगर आप चाहते हैं अपनी ज़िंदगी में धन प्राप्ति, सुख समृद्धि, खुशियों, तो दोस्तों आपको यही करना है, भगवान शनिदेव का स्मरण करना है, यानी कि उनके मंत्रों का जाप 108 बार करना है। आपकी ज़िंदगी में देखो खुशियाँ ही खुशियाँ आ जाएगी, मन चाहे फल वर मिलेगा आपको। आपका घर में बच्चों का स्वास्थ्य ठीक बना रहेगा, माता पिता का स्वास्थ्य ठीक बना रहेगा और आपके घर में हमेशा धन का भंडार लगा रहेगा। तो दोस्तों, अपने घर में व्यापार, छोटे बड़े काम का कारोबार भी होगा ना, तो वो भी आपका बहुत तेज़ी से चलने लगेगा। बहुत जल्दी ही आपकी हर सारी मनोकामनाएं पूर्ण होंगी। तो दोस्तों, आपको क्या करना है, वीडियो को दिल से लाइक करना है, चैनल सब्सक्राइब करना है ज्ञान के सागर को, और प्यारा सा कमेंट जरूर करना है। कमेंट बॉक्स में जय शनिदेव जरूर लिखें, ताकि भगवान के चरणों में आप सभी भक्तों की हाजिरी लग जाएगी। तो दोस्तों, आपको अगर दिल खोल के शेयर करनी है वीडियो, तो आप देखेंगे कि आप पर शनिदेव भगवान की कृपा बहुत ज़्यादा होगी। और दोस्तों, वीडियो को हाइप जरूर कीजिएगा, ताकि सब लोगों के लिए ये वीडियो बेनिफिट कर सके, यानी कि उनके जीवन में खुशियाँ ला सके। तो प्लीज़ दोस्तों, 108 बार ज़रूर जाप करना है। किसी कारणवश अगर आप जाप करने में असमर्थ हैं तो वीडियो के माध्यम से आप इस मंत्र को ज़रूर सुनें। सुनने मात्र से ही आपकी सभी मनोकामनाएं पूरी होगी। शनिदेव भगवान कर्म के फलदाता माने जाते हैं। दोस्तों, जब भी आप कोई कार्य करते हो तो उसके पीछे फल देने वाला शनिदेव भगवान ही होता है। तो इसलिए अच्छे कर्म कीजिए और फल की इच्छा ना कीजिए, यानी कि फल तो भगवान अपने आप देगा अच्छे कर्म करने के अनुसार। तो आप देखेंगे भगवान शनिदेव को प्रसन्न करना बहुत आसान है। आप ज़रूर से ज़्यादा शनिदेव भगवान प्रसन्न करने के लिए उनके मंत्रों का उच्चारण जरूर कीजिए। तो चलिए दोस्तों, मंत्र हमारा इस प्रकार है। ओम नीलांजन समाभास रविपुत्र यमाग्रजं छायामातण्ड संभूते तेन मामि शनिश्चरम्। ॐ नीलांजन समाभास रविपुत्र यमाग्रजं छायामातण्ड संभूते तेन मामि शनिश्चरम्। ॐ नीलांजन समाभास रविपुत्र यमाग्रजं छायामातण्ड संभूते तेन मामि शनिश्चरम्। ॐ नीलांजन समाभास रविपुत्र यमाग्रजं छायामातण्ड संभूते तेन मामि शनिश्चरम्। ॐ नीलांजन समाभास रविपुत्र यमाग्रजं छायामातण्ड संभूते तेन मामि शनिश्चरम्। ॐ नीलांजन समाभास रविपुत्र यमाग्रजं छायामातण्ड संभूते तेन मामि शनिश्चरम्। नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन। समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजं। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्। छायामातण्डसम्भूते ते नमामि शनिश्चरम्। ॐ नीलाञ्जन समाभास रविपुत्र यमाग्रजम्।